गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। रामानुजदयापात्रं ज्ञानवैराग्यभूषणं श्रीमद्वेङ्कटनाथार्यं वन्दे वेदान्तदेशिकं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्म व्यामोहतस्तदितराणि तृणाय मेने। अस्मद्गुरोर्भगवतोस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्मयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च माधावय भट्टनाथ श्रीभक्तिसारकुलशेखर योगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। श्रीमान् वेङ्कटनाथार्यः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। 41ರಿಂದ 50 ಆಗ್ಬೇಕೇನಲ್ವಾ? ಜೊತೆನೆ ಹೇಳೋದು ಇಲ್ಲ? ಹೇಳ್ಬೇಕೀಗ ನಾನು. ಸರಿ, ಚೊಲ್ಲೆ 41ರಿಂದ 50ವರೆಗೂ. ಓಕೆ. ಆಜ್ಞಾಂ ಖ್ಯಾತಿಂ ಧನಮನುಚರಾನಾಧಿರಾಜ್ಯಾಧಿಕಂ ವಾ ಕಾಲೇ ದೃಷ್ಟ್ವಾ ಕಮಲವಸತೇರಪ್ಯಕಿಂಚಿತ್ ಕರಾಣಿ ಪದ್ಮಾಕಾಂತಂ ಪ್ರಣೀತವತಿ ಪಾಲನೇನನ್ಯಸಾध्ये ಪ್ರಣೀತವತೀಂ, ಅಂಕರ, ಪ್ರಣೀತವತೀಂ ಪಾಲನೇನನ್ಯಸಾध्ये. आज्ञां ख्यातिं धनमनुचरानाधिराज्याधिकं वा काले दृष्ट्वा कमलवसतेरप्यकिञ्चित् कराणि पद्माकान्तं प्रणिहितवतीं पालनेनन्यसाध्ये साराभिज्ञा जगति कृतिनः संश्रयन्ते दये त्वाम्। प्राजापत्य प्रभृति विभवं प्रेक्ष्य पर्याय दुःखं जन्माकाङ्क्षन् वृषगिरिवने जग्मुषां तस्थुषां वा आशासानाः कतिचन विभोः त्वत्परिष्वङ्गधन्यैः अङ्गीकारं क्षणमपि दये हार्दतुङ्गैरपाङ्गैः। नाभीपद्म स्फुरणसुभगा नव्यनीलोत्पलाभा क्रीडाशैलं कमपि करुणे वृण्वती वेङ्कटाख्यम्। शीता नित्यं प्रसदनवती श्रद्दधानावगाह्या दिव्या काचिज्जयति महती दीर्घिका तावकीन। यस्मिन् दृष्टे तदितरसुखैर्गम्यते गोष्पदत्वं सत्यं ज्ञानं त्रिभिरवधिभिर्मुक्तमानन्दसिन्धुम्। त्वत् स्वीकारात्तमिह कृतिनः सूरिवृन्दानुभाव्यं नित्या पूर्वं निधिमिव दये निर्विशन्त्यञ्जनाद्रौ। सारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुराशेः काले काले घनरसवती कालिकेवानुकम्पे। व्यक्तोन्मेषा मृगपतिगिरौ विश्वमाप्याययन्ति शीलोपग्नं क्षरति भवती शीतलं सद्गुणौघम्। भीमे नित्यं भवजलनिधौ मज्जतां मानवानाम् आलम्बार्थं वृषगिरिपतिस्त्वन्नि योगात् प्रयुङ्क्ते। प्रज्ञासारं प्रकृतिमहता मूलभागेन जुष्टं शाखाभेदैः सुभगमनघं शाश्वतं शास्त्रपाणिम्। विद्वत्सेवा कतकनिकषैर्वीतपङ्काशयानां पद्माकान्तः प्रणयति दये दर्पणं ते स्वशास्त्रम् लीला दक्षां त्वदनवसरे लालयन् विप्रलीप्सां मायाशास्त्राण्यपि शमयितुं त्वत्प्रपन्न प्रतीपान् दैवात् प्राप्ते वृषगिरितटं देहिनि त्वन्निदानात् स्वामिन् पाहीत्यवशवचने विन्दति स्वापमन्त्यम् देव श्रीमान् दिशति करुणे दृष्टिमिच्छन् त्वदीयाम् उद्घातेन श्रुतिपरिषदाम् उत्तरेणाभिमुख्यम् श्रेयःसूतिं सकृदपि दये सम्मतां यः सखीं ते शीतोदाराम् अलभत जनः श्रीनिवासस्य दृष्टिम् देवादीनाम् अयम् अनृणतां देहवत्वेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनघैः पूर्यते त्वत्प्रयुक्तैः दिव्यापाङ्गं दिशसि करुणे येषु सद्देशिकात्मा क्षिप्रं प्राप्ता वृषगिरिपतिं क्षत्रबन्ध्वादयस्ते विश्वाचार्या विधिशिवमुखाः स्वाधिकारोपरुद्धाः मन्ये माता जड इव सुते वत्सला मादृशे त्वम्। ಆಚಾ 51 ಏನಾಗಡು ನೆಕ್ಸ್ಟ್. ರೆಂಡ ವಿಶೇಷಣ ಇದೆ. ಅತಿ ಕೃಪಣೋಪಿ ಜಂತುರಧಿಗಮ್ಯ ದಯೆ ಭವತೀಂ ಅಶಿಥಿಲ ಧರ್ಮ ಸೇತು ಪದವೀಂ ರುಚಿರಾಮಚಿರಾತ್. ಅತಿ ಕೃಪಣೋಪಿ ಜಂತುರಧಿಗಮ್ಯ ದಯೆ ಭವತೀಂ ಅಶಿಥಿಲ ಧರ್ಮ ಸೇತು ಪದವೀಂ ರುಚಿರಾಂ ಅಚಿರಾತ್. ಅತಿ ಕೃಪಣೋಪಿ ಜಂತುರಧಿಗಮ್ಯ ದಯೆ ಭವತೀಂ ಅಶಿಥಿಲ ಧರ್ಮ ಸೇತು ಪದವೀಂ ರುಚಿರಾಂ ಅಚಿರಾತ್. ಅಮಿತಮಹೋರ್ಮಿ ಜಾಲಮತಿಲಂಘ್ಯ ಭವಾಂಬುನಿಧಿಂ ಭವತಿ ವೃಷಾಚಲೇಶ ಪದಪತ್ತನ ನಿತ್ಯಧನೀ. ಅಮಿತಮಹೋರ್ಮಿ ಜಾಲಮತಿಲಂಘ್ಯ ಭವಾಂಬುನಿಧಿಂ ಭವತಿ ವೃಷಾಚಲೇಶ ಪದಪತ್ತನ ನಿತ್ಯಧನೀ. ಅಮಿತಮಹೋರ್ಮಿ ಜಾಲಮತಿಲಂಘ್ಯ ಭವಾಂಬುನಿಧಿಂ ಭವತಿ ವೃಷಾಚಲೇಶ ಪದಪತ್ತನ ನಿತ್ಯಧನೀ. ಅಭಿಮುಖ ಭಾವ ಸಂಪದಭಿಸಂಭವಿನಾಂ ಭವಿನಾಂ ಕ್ವಚಿದುಪಲಕ್ಷಿತ ಕ್ವಚಿದಭಂಗುರ ಗೂಢಗತಿಃ. ಅಭಿಮುಖ ಭಾವ ಸಂಪದಭಿಸಂಭವಿನಾಂ ಭವಿನಾಂ ಕ್ವಚಿದುಪಲಕ್ಷಿತ ಕ್ವಚಿದಭಂಗುರ ಗೂಢಗತಿಃ. ಅಭಿಮುಖ ಭಾವ ಸಂಪದಭಿಸಂಭವಿನಾಂ ಭವಿನಾಂ ಕ್ವಚಿದುಪಲಕ್ಷಿತ ಕ್ವಚಿದಭಂಗುರ ಗೂಢಗತಿಃ. ವಿಮಲ ರಸಾವಹಾ ವೃಷಗಿರೀಶ ದಯೆ ಭವತಿ ಸಪದಿ ಸರಸ್ವತಿ ವಶಮಯತ್ಯಗಮ ಪ್ರತಿಘಂ. ವಿಮಲ ರಸಾವಹಾ ವೃಷಗಿರೀಶ ದಯೆ ಭವತಿ ಸಪದಿ ಸರಸ್ವತಿ ವಶಮಯತ್ಯಗಮ ಪ್ರತಿಘಂ. ವಿಮಲ ರಸಾವಹಾ ವೃಷಗಿರೀಶ ದಯೆ ಭವತಿ ಸಪದಿ ಸರಸ್ವತಿ ವಶಮಯತ್ಯಗಮ ಪ್ರತಿಘಂ. ಅಪಿ ಕರುಣೆ ಜನಸ್ಯ ತರುಣೇಂದು ವಿಭೂಷಣತಾಂ ಅಪಿ ಕಮಲಾಸನತ್ವಮಪಿ ಧಾಮ ವೃಷಾದ್ರಿಪತೇಃ. ಅಪಿ ಕರುಣೆ ಜನಸ್ಯ ತರುಣೇಂದು ವಿಭೂಷಣತಾಂ ಅಪಿ ಕಮಲಾಸನತ್ವಮಪಿ ಧಾಮ ವೃಷಾದ್ರಿಪತೇಃ. ಅಪಿ ಕರುಣೆ ಜನಸ್ಯ ತರುಣೇಂದು ವಿಭೂಷಣತಾಂ ಅಪಿ ಕಮಲಾಸನತ್ವಮಪಿ ಧಾಮ ವೃಷಾದ್ರಿಪತೇಃ. ಭರತಮತಾವಶೇನ ತನುತೇನನುತೆ ವಿತತಿಃ. परहितवर्ष्मणा परिपचेळिमकेळिमती तरतमतावशेन तनुते ननुते विततिः परहितवर्ष्मणा परिपचेळिम केळिमती तरतमतावशेन तनुते ननुते विततिः परहितवर्ष्मणा परिपचेळिमकेळिमती धृतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथ पादपरिरम्भवती भवती धृतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथ पादपरिरम्भवती भवती धृतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथ पादपरिरम्भवती भवती अविदितवैभवापि सुरसिन्धुरिवातनुते सकृदवगाहमानमपतापमपापमपि अविदितवैभवापि सुरसिन्धुरिवातनुते सकृदवगाहमानमपतापमपापमपि अविदितवैभवापि सुरसिन्धुरिवातनुते सकृदवगाहमानमपतापमपापमपि निगमसमास्थित निखिल लोक समृद्धिकरी भजदघकूलमुद्रु जगति परितप्तहिता निगमसमाश्रिता निखिल लोक समृद्धिकरी भजदघकूलमुद्रु जगति परितप्तहिता निगमसमाश्रिता निखिल लोक समृद्धिकरी भजदघकूलमुद्रु जगति परितप्तहिता प्रकटित हंसमत्य कमठाद्यवतारशता विबुध सरिच्छ्रियं वृषगिरीश दये वहसि प्रकटित हंसमत्स्य कमठाद्यवतारशता विबुध सरिच्छ्रियं वृषगिरीश दये वहसि प्रकटित हंसमत्स्य कमठाद्यवतारशता विबुध सरिच्छ्रियं वृषगिरीश दये वहसि जगति मितं पचात्वदितरा तुदये तरला फलनियमोज्झिता भवति सन्तपनाय पुनः जगति मितं पचात्वदितरा तुदये तरला फलनियमोज्झिता भवति सन्तपनाय पुनः जगति मितं पचात्वदितरा तु ये दये जगति मितं पचात्वदितरा तु दये तरला फलनियमोज्झिता भवति सन्तपनाय पुनः त्वमिह निरङ्कुश प्रशकनादि विभूतिमती वितरसि देहिनां निरवधिं वृषशैलनिधिम् त्वमिह निरङ्कुश प्रशकनादि विभूतिमती वितरसि देहिनां निरवधिं वृषशैलनिधिम् त्वमिह निरङ्कुश प्रशकनादि विभूतिमती वितरसि देहिनां निरवधिं वृषशैलनिधिम् सकरुणलौकिक प्रभु परिग्रह निग्रहयोः नियतिमुपाधिचक्र परिवृत्ति परम्परया सकरुणलौकिक प्रभु परिग्रह निग्रहयोः नियतिमुपाधिचक्र परिवृत्ति परम्परया सकरुणलौकिक प्रभु परिग्रह निग्रहयोः नियतिमुपाधिचक्र परिवृत्ति परम्परया वृषभमहीधरेश करुणे वितरङ्गयतां श्रुतिमित सम्पदि त्वयि कथं भविता विषयः। वृषभ 70 ತನಕ ಆಯ್ಕನ ತಂಬಿ ಇದು ಆಯಿಂತ ಇದು ಇನ್ನೊರ್ಷಿ ನಾನೇ ಚೊಲ್ಲೋಣ ಮಾಡಿದ್ದೆ. இப்போ கண்டினியூ பண்ணு. ವೃಷಭ ಇದು ವೃಷಭ ಮಹೇಶ್ವರ ವೃಷಭ ಮಹೀಧರೇಶ ಕರುಣೆ ವೃಷಭ ಮಹೀಧರೇಶ ಕರುಣೆ ವಿತರಂಗಯತಾಂ ಶ್ರುತಿಮಿತ ಸಂಪದಿ ತ್ವಯಿ ಕಥಂ ಭವಿತಾ ವಿಷಯಃ. ವೃಷಭ ಮಹೀಧರೇಶ ಕರುಣೆ ವಿತರಂಗಯತಾಂ श्रुतिमित सम्पदि त्वयि कथं भविता विषयः. 58 ಎಲ್ಲ ಬರೋ ವಿಷಯ ಚೊಲ್ಕಿಟ್ ಪಾಯಿಂಟ್ ಮುನ್ಕ ಅಂಡ್ ವಿಷಯ ಆಯ್ಕೆ ನಾನಕ್ಕ. ವೃಷಗಿರಿ ಕೃಷ್ಣ ಚೊಲ್ಲಟ್ಮಾ. वृषगिरि कृष्ण मेघ जनितां जनितापहरां त्वदभिमतिं सुवृष्टिमुपजीव्य निवृत्ततृषः बहुषु जलाशयेषु बहुमानमप्योह्यदये न जहति सत्पथं जगति चातकवत्कृतिनः त्वदुदयतूलिकाभिरमुना वृषशैलजुषा स्थिरचरशिल्पिनैव परिकल्पितचित्रधियः यतिपतियामुनः प्रभृतयः प्रथयन्ति दये जगति हितं न नस्त्वयि भरन्यसनादधिकम् मृदु हृदये दये मृदितकामहिते महिते धृतविबुधे बुधेषु विततात्मधुरे मधुरे वृषगिरि सार्वभौम दयिते मयिते महतीं भौकनिधे निधेहि भवमूल हरां लहरीम्. अकूपारहिरेकोदक समय वैतण्डिक जवैरनिर्वाप्यां क्षिप्रं क्षपयितुमविद्यक्य बडबाम्. अकूपारैरेकोदक समय वैतण्डिक जवैरनिर्वाप्यं क्षिप्रं क्षपयितुमविद्याख्य बडबाम्. अकूपारैरेकोदक समय वैतण्डिक जवैरनिर्वाप्यं क्षिप्रं अनिर्वाप्यां दीर्घ अनिर्वाप्यां क्षिप्रं अकूपारैरेकोदक समय वैतण्डिक जवैरनिर्वाप्यां क्षिप्रं क्षपयितुमविद्याख्य बडबाम्. कृपे त्वं तत्तादृक् प्रतिम वृष पृथ्वीधरपति स्वरूप द्वैगुण्य द्विगुण निज बिन्दुः प्रभवसि. कृपे त्वं तत्तादृक् प्रतिम वृष पृथ्वीधरपति स्वरूपद्यै स्वरूपद्वैगुण्य. स्वरूपद्वै अन्ना? आमा. स्वरूपद्वै गुण्यद्विगुण निज बिन्दुः प्रभवसि. कृपे त्वं तत्तादृक् प्रतिम वृष पृथ्वीधरपति स्वरूपद्वै गुण्य द्विगुण निज बिन्दुः प्रभवसि. विवित्सा वेताळी विगम परिशुद्धेऽपि हृदये पटु प्रत्याहार प्रभृति पुटपाक प्रचकिताः. विवित्सा वेताळी विगम परिशुद्धेऽपि हृदये पटु प्रत्याहार प्रभृति पुटपाक प्रचकिताः. विवित्सा वेताळी विगम परिशुद्धेऽपि हृदये पटु प्रत्याहार प्रभृति पुटपाक प्रचकिताः. नमन्तस्त्वां नारायण शिखरि कूटस्थ करुणे निरुद्धत्वद्रोहान् नृपति सुत नीतिं न जहति. नमन्तस्त्वां नारायण शिखरि कूटस्थ करुणे निरुद्धत्वद्रोहान् नृपति सुत नीतिं न जहति. नमन्तस्त्वां नारायण शिखरि कूटस्थ करुणे निरुद्धत्वद्रोहा नृपति सुत नीतिं न जहति. अनन्यादीनः सन् भवति परतन्त्रः प्रणमतां कृपे सर्वद्रष्टा न गणयति तेषाम् अपकृतिम्. अनन्याधीनः सन् भवति परतन्त्रः प्रणमतां कृपे सर्वद्रष्टा न गणयति तेषाम् अपकृतिम्. अनन्याधीनः सन् भवति परतन्त्रः प्रणमतां कृपे सर्वद्रष्टा न गणयति तेषाम् अपकृतिम्। पतिस्त्वत्पारार्थं पारार्थ्यं पतिस्त्वत्पारार्थ्यं प्रथयति वृषक्ष्माधरपतिः व्यवस्थां वै यात्यादिति विघटयन्ती विहरसि। पतिस्त्वत्पारार्थ्यं प्रथयति वृषक्ष्मा। वृषक्ष्माधर। ओके। वृषक्ष्माधरपतिः। पतिस्त्वत्पारार्थ्यं प्रथयति वृषक्ष्माधरपतिः व्यवस्थां वैयात्यादिति विघटयन्ती विहरसि। पतिस्त्वत्पारार्थ्यं प्रथयति वृषक्ष्माधरपतिः व्यवस्थां वैयात्यादिति विघटयन्ती विहरसि। अपां पत्युः शत्रून् सहनमुनेर्धर्म निगलं कृपे काकस्यैकं हितमिति हिनस्ति स्म नयनम्। अपां पत्युः शत्रून् सहनमुनेर्धर्म निगलं कृपे काकस्यैकं हितमिति हिनस्ति स्म नयनम्। अपां पत्युः शत्रून् सहनमुनेर्धर्म निगलं कृपे काकस्यैकं हितमिति हिनस्ति स्म नयनम्। विलीन स्वातन्त्र्यो वृषगिरिपतिस्त्वद्विहृतिभिः दिशत्येवं देवो जनितसुगतिं दण्डनविधिम्। विलीन स्वातन्त्र्यो वृषगिरिपतिस्त्वद्विहृतिभिः दिशत्येवं देवो जनितसुगतिं दण्डनविधिम्। विलीन स्वातन्त्र्यो वृषगिरिपतिस्त्वद्विहृतिभिः दिशत्येवं देवो जनितसुगतिं दण्डनविधिम्। निषादानां नेतः कपिकुलपतिः कापि शबरी कुचेलः कुब्जासा व्रजयुवतयो बाल्यकृदिति। निषादानां नेता कविकुलपतिः कापि शबरी कुचेलः कुब्जा सा व्रजयुवतयो माल्यकृदिति। निषादानां नेता कविकुलपतिः कापि शबरी कुचेलः कुब्जा सा व्रजयुवतयो माल्यकृदिति। अमीषां निम्नत्वं वृषगिरिपतेरुन्नतिमपि प्रभूतैः स्रोतोभिः प्रसभमनुकम्पे समयसि। अमीषां निम्नत्वं वृषगिरिपतेरुन्नतिमपि प्रभूतैः स्रोतोभिः प्रसभमनुकम्पे समयसि। अमीषां निम्नत्वं वृषगिरिपतेरुन्नतिमपि प्रभूतैः स्रोतोभिः प्रसभमनुकम्पे समयसि। त्वया दृष्टस्तुष्टिं भजति परमेष्ठी निजपदे वहन्मूर्तिरष्टौ विहरति मृडानी परिबृढः। त्वया दृष्टस्तुष्टिं भजति परमेष्ठी निजपदे वहन्मूर्तिरष्टौ विहरति मृडानी परिबृढः। त्वया दृष्टस्तुष्टिं भजति परमेष्ठी निजपदे वहन्मूर्तिरष्टौ विहरति मृडानी परिबृढः। बिभर्ति स्वाराज्यं वृषशिखरि शृङ्गारि करुणे शुनासीरो देवासुर समरनासीर सुभटः। बिभर्ति स्वाराज्यं वृषशिखरि शृङ्गारि करुणे शुनासीरो देवासुर समरनासीर सुभटः। बिभर्ति स्वाराज्यं वृषशिखरि शृङ्गारि करुणे शुनासीरो देवासुर समरनासीर सुभटः। ದಯೇ ದುಗ್ಧೋದನ್ಯದ್ವ್ಯತಿಯುತ ಸುಧಾ ಸಿಂಧು ನಯತಃ ತ್ವದಾಶ್ಲೇಷಾನ್ ನಿತ್ಯಂ ಜನಿತಮೃತ ಸಂಜೀವನ ದಶಾಃ. ದಯೇ ದುಗ್ಧೋದನ್ವದ್ವೈ ಧನ್ವದ್ವ್ಯತಿಯುತ ದಯೇ ದುಗ್ಧೋದನ್ವದ್ವ್ಯತಿಯುತ ಸುಧಾ ಸಿಂಧು ನಯತಃ ತ್ವದಾಶ್ಲೇಷಾನ್ ನಿತ್ಯಂ ಜನಿತಮೃತ ಸಂಜೀವನ ದಶಾಃ. ದಯೇ ದುಗ್ಧೋದನ್ವದ್ವ್ಯತಿಯುತ ಸುಧಾ ಸಿಂಧು ನಯತಃ ತ್ವದಾಶ್ಲೇಷಾನ್ ನಿತ್ಯಂ ಜನಿತಮೃತ ಸಂಜೀವನ ದಶಾಃ. ತ್ವದಂತೆ ದಾಂತೇಭ್ಯಸ್ತುತಿ ವದನ ಕರ್ಪೂರ ಗುಳಿಕಾಃ ವಿಶೃಣ್ವಂತಶ್ಚಿತ್ತಂ ವೃಷಶಿಖರಿ ವಿಶ್ವಂಭರ ಗುಣಾಃ. स्वदन्ते दान्तेभ्यः श्रुतिवदन कर्पूरगुलिकाः विशृण्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः। स्वदन्ते दान्तेभ्यः श्रुतिवदन कर्पूरगुलिकाः विशृण्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः। ಜಗಜ್ಜನ್ಮಸ್ಥೇಮ ಪ್ರಳಯ ರಚನಾ ಕೇಳಿ ರಸಿಕೋ ವಿಮುಕ್ತೈಕದ್ವಾರಂ ವಿಘಟಿತ ಕವಾಟಂ ಪ್ರಣಯಿನಾಂ. ಜಗಜ್ಜನ್ಮಸ್ಥೇಮ ಪ್ರಳಯ ರಚನಾ ಕೇಳಿ ರಸಿಕೋ ವಿಮುಕ್ತ್ಯೇಕದ್ವಾರಂ ವಿಘಟಿತ ಕವಾಟ. ವಿಮುಕ್ತ್ಯೈಕ ವಿಮುಕ್ತ ಏಕ ವಿಮುಕ್ತ್ಯೈಕ ದ್ವಾರಂ. ಅಯ್ಯ ಅದ. ಹಾ. ಜಗಜ್ಜನ್ಮಸ್ಥೇಮ ಪ್ರಳಯ ರಚನಾ ಕೇಳಿ ರಸಿಕೋ ವಿಮುಕ್ತೈಕದ್ವಾರಂ ವಿಮುಕ್ತ್ಯೈಕ ವಿಮುಕ್ತ್ಯೈಕ. ಯಾವತ್ತು ಇಕ್ಕನ 50 ಇಕ್ಕದ ಅದಕ್ಕ. ಆಮ ಆಮ ಯಾವತ್ತು 52 ಬರ್ಬೇಕು. ಓಕೆ, ವಿಮುಕ್ತ್ಯೈಕ. ಹಾ. ಜಗಜ್ಜನ್ಮಸ್ಥೇಮ ಪ್ರಳಯ ರಚನಾ ಕೇಳಿ ರಸಿಕೋ ವಿಮುಕ್ತ್ಯೈಕದ್ವಾರಂ ವಿಘಟಿತ ಕವಾಟಂ ಪ್ರಣಯಿನಾಂ. ಜಗಜ್ಜನ್ಮಸ್ಥೇಮ ಪ್ರಳಯ ರಚನಾ ಕೇಳಿ ರಸಿಕೋ ವಿಮುಕ್ತ್ಯೈಕದ್ವಾರಂ ವಿಘಟಿತ ಕವಾಟಂ ಪ್ರಣಯಿನಾಂ. ಇತಿ ತ್ವಯ್ಯಾಯತ್ತಂ ದ್ವಿತಯಮುಪಧೀಕೃತ್ಯ ಕರುಣೆ ವಿಶುದ್ಧಾನಾಂ ವಾಚಾಂ ವೃಷಶಿಖರಿನಾಥಸ್ತುತಿಪದಂ. ಇತಿ ತ್ವಯ್ಯಾಯತ್ತಂ ದ್ವಿತಯಮುಪಧೀಕೃತ್ಯ ಕರುಣೆ ವಿಶುದ್ಧಾನಾಂ ವಾಚಾಂ ವೃಷಶಿಖರಿನಾಥಸ್ತುತಿಪದಂ. ಇತಿ ತ್ವಯ್ಯಾಯತ್ತಂ ದ್ವಿತಯಮುಪಧೀಕೃತ್ಯ ಕರುಣೆ ವಿಶುದ್ಧಾನಾಂ ವಾಚಾಂ ವೃಷಶಿಖರಿನಾಥಸ್ತುತಿಪದಂ. ಕಲಿಕ್ಷೋಭೋನ್ಮೀಲತ್ ಕ್ಷಿತಿಕಲುಷಕೂಲಂಕಷಜವೈಃ ಅವಿಚ್ಛೇದೈರೇತೈರಾವಟತಟ ವೈಷಮ್ಯರಹಿತೈಃ. ಕಲಿಕ್ಷೋಭೋನ್ಮೀಲತ್ ಕ್ಷಿತಿಕಲುಷಕೂಲಂಕಷಜವೈಃ ಅವಿಚ್ಛೇದೈರೇತೈರವಟತಟ ವೈಷಮ್ಯರಹಿತೈಃ. ಕಲಿಕ್ಷೋಭೋನ್ಮೀಲತ್ ಕ್ಷಿತಿಕಲುಷಕೂಲಂಕಷಜವೈಃ ಅವಿಚ್ಛೇದೈರೇತೈರವಟತಟ ವೈಷಮ್ಯರಹಿತೈಃ. ಪ್ರವಾಹೈಸ್ತೆ ಪದ್ಮಾಸಹಚರ ಪರಿಷ್ಕಾರಿಣಿ ಕೃಪೆ ವಿಕಲ್ಪಂತೆ ನಲ್ಪಾಃ ವೃಷಶಿಖರಿಣೋ ನಿರ್ଝರ ಗುಣಾಃ. ಪ್ರವಾಹೈಸ್ತೆ ಪದ್ಮಾಸಹಚರ ಪರಿಷ್ಕಾರಿಣಿ ಕೃಪೆ ವಿಕಲ್ಪಂತೆ ನಲ್ಪಾಃ ವೃಷಶಿಖರಿಣೋ ನಿರ್ଝರ ಗುಣಾಃ. ಪ್ರವಾಹೈಸ್ತೆ ಪದ್ಮಾಸಹಚರ ಪರಿಷ್ಕಾರಿಣಿ ಕೃಪೆ ವಿಕಲ್ಪಂತೆ ನಲ್ಪಾಃ ವೃಷಶಿಖರಿಣೋ ನಿರ್ଝರಾಃ. ಅಖಿಲಂ ಚೇತೋ ವೃತ್ತೇ ಕಿಮಿದಮಿತಿ ವಿಸ್ಮೇರ ಭುವನಂ ಕೃಪೆ ಸಿಂಹಕ್ಷ್ಮಾಭೃತ್ ಕೃತ ಮುಖ. चमत्कारकरणम्। खिलं चेतो वृत्तेः किमिदमिति विस्मेरभुवनं कृपे सिंहक्ष्माभृत् कृतमुखचमत्कारकरणम्। खिलं चेतो वृत्तेः किमिदमिति विस्मेरभुवनं कृपे सिंहक्ष्माभृत् कृतमुखचमत्कारकरणम्। भरन्यासच्छन्न प्रबल वृजिन प्राभृतभृतां प्रतिप्रस्थानन्ते श्रुतिनगर शृङ्गाटकजुषः। भरन्यासच्छन्न प्रबल वृजिन प्राभृतभृतां प्रतिप्रस्थानं ते श्रुतिनगर शृङ्गाटकजुषः। भरन्यासच्छन्न प्रबल वृजिन प्राभृतभृतां प्रतिप्रस्थानं ते श्रुतिनगर शृङ्गाटकजुषः। त्रिविध चिदचित्सत्तास्तेम प्रवृत्ति नियामिका। त्रिविध चिदचित्सत्तास्थेम प्रवृत्ति नियामिका। त्रिविध चिदचित्सत्ता स्थेम प्रवृत्ति नियामिका। वृषगिरि विभोरिच्छा सा त्वं परैरपराहता। वृषगिरि विभोरिच्छा सा त्वं परैरपराहता। वृषगिरि विभोरिच्छा सा त्वं परैरपराहता। कृपण भरभृत् किं कुर्वाण प्रभूत गुणान्तरा। कृपण भरभृत् किं कुर्वाण प्रभूत गुणान्तरा। कृपण भरभृत् किं कुर्वाण प्रभूत गुणान्तरा। वहसि करुणे वैचक्षण्यं मदीक्षण साहसे। वहसि करुणे वैचक्षण्यं मदीक्षण साहसे। वहसि करुणे वैचक्षण्यं मदीक्षण साहसे। वृषगिरिपतेर्हृद्या विश्वावतार सहायिनी। वृषगिरिपतेर्हृद्या विश्वावतार सहायिनी। वृषगिरिपतेर्हृद्या विश्वावतार सहायिनी। शपित निखिलावद्या देवी क्षमादि निषेविता। शपित निखिलावद्या देवी क्षमादि निषेविता। शपित निखिलावद्या देवी क्षमादि निषेविता। भुवन जननी पुंसां भोगापवर्ग विधायिनी। भुवन जननी पुंसां भोगापवर्ग विधायिनी। भुवन जननी पुंसां भोगापवर्ग विधायिनी। वितमसि पदे व्यक्तिं नित्यां बिभर्षि दये स्वयं। वितमसि पदे व्यक्तिं नित्यां बिभर्षि दये स्वयं। वितमसि पदे व्यक्तिं नित्यां बिभर्षि दये स्वयं। स्वयमुदयिनः सिद्धाद्याविष्कृताश्च शुभालयाः। स्वयमुदयिनः सिद्धाद्याविष्कृताश्च शुभालयाः। स्वयमुदयिनः सिद्धाद्याविष्कृताश्च शुभालयाः। विविध विभव व्यूहा वासाः परञ्च पदं विभोः। विविध विभव व्यूहा वासाः परं च पदं विभोः। विविध विभव व्यूहा वासाः परं च पदं विभोः। वृषगिरिमुखे श्वेतेष्विच्छावधि प्रतिलब्धये। वृषगिरिमुखे श्वेते स्विच्छावधि प्रतिलब्धये। वृषगिरिमुखे श्वेते स्विच्छावधि प्रतिलब्धये। दृढ विनिहिता निःश्रेणिस्त्वं दये निज पर्वभिः। दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः। दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः। हितमिति जगद्दृष्ट्या क्लृप्त्रैर्क्लृप्तफलान्तरैः क्लृप्तैरक्लृप्तफलान्तरैः। हितमिति जगद्दृष्ट्या क्लृप्तैरक्लृप्तफलान्तरैः। हितमिति जगद्दृष्ट्या क्लृप्तैरक्लृप्तफलान्तरैः। अमतिविहितैरन्यैर्धर्मायितैश्च यदृच्छया। अमतिविहितैरन्यै धर्मायितैश्च यदृच्छया। अमतिविहितैरन्यैर्धर्मायितैश्च यदृच्छया। परिणत बहुच्छद्मा पद्मा सहायदये स्वयं। परिणत बहुच्छद्मा पद्मा सहायदये स्वयं। परिणत बहुच्छद्मा पद्मा सहायदये स्वयं। प्रदिशसि निजाभिप्रेतं नः प्रशम्यादपत्रपः। ಪ್ರಶಮ್ಯವಾದ ಪ್ರಶಾಮ್ಯಾನುದಿಕನ್ನ ಪ್ರಶಾಮ್ಯತ್ ಅಪತ್ರಪ ಪ್ರಶಾಮ್ಯದ ಅಪತ್ರಪ ದಕಾರವನ್ನ ತಕಾರದಲ್ಲ. ಓಕೆ. ಪ್ರಶಾಮ್ಯದಪತ್ರಪ. ಪ್ರದಿಶಸಿ ನಿಜಾಭಿಪ್ರೇತಂ ನ ಪ್ರಶಾಮ್ಯದಪತ್ರಪ. ಪ್ರದಿಶಸಿ ನಿಜಾಭಿಪ್ರೇತಂ ನಃ ಪ್ರಶಾಮ್ಯದಪತ್ರಪ. ಅತಿವಿದಿಶಿ ವೈರೈಶ್ವರ್ಯಾತ್ಮಾನುಭೂತಿರಸೈರ್ಜನಾನ್. ಅತಿವಿಧಿಷಿ ವೈರೈಶ್ವರ್ಯಾತ್ಮಾನುಭೂತಿರಸೈರ್ಜನಾನ್. ಅತಿವಿಧಿಷಿ ವೈರೈಶ್ವರ್ಯಾತ್ಮಾನುಭೂತಿರಸೈರ್ಜನಾನ್. ಅಹೃದಯಮಿಹೋಪಚ್ಛಂದ್ಯೈಷಾಮಸಂಗ ದಶಾರ್ಥಿನಿ. ಅಹೃದಯಮಿಹೋಪಚ್ಛಂದ್ಯೈಷಾಮ ಸಂಗದಶಾರ್ಥಿನಿ. ಅಹೃದಯಮಿಹೋಪಚ್ಛಂದ್ಯೈಷಾಮ ಸಂಗದಶಾರ್ಥಿನಿ. ಛಂದ್ಯೈಷಾಂ ಅಸಂಗ ದಶಾರ್ಥಿನಿ. ತೃಷಿತ ಜನತಾ ತೀರ್ಥ ಸ್ನಾನ ಕ್ರಮ ಕ್ಷಪಿತೈನಸಾಂ. இங்க ஷாம் அசங்கா பண்ணிக்கணுமா? ஓகே. ಸಣ್ಣ ತೊಣೆ சேர்ந்தாக்காச்சு. ஷாம நான் இப்ப சொல்லிட்டேனே, ஷாமா விட்டுட்டேன், அப்புறம் சங்க தசார்த்தினி சொல்லிட்டேன், தப்பனா அது? ஏஷாம் அசங்க தசார்த்தினி. அஹ்ருதய மிஹோபச்சந்யை ஷாம சங்க தசா. ಛಂದೋ ಛಂದ ಛಂದ್ಯೈಷಾಂ ಛಂದ್ಯ ಏಷಾಂ ಛಂದ್ಯ ಏಷಾಂ ಅಸಂಗ ದಶಾರ್ಥಿನಿ ಪದ ಬಿಡಿಸಿದ್ರೆ. ಓಕೆ. ಹೃದಯ ಮಿಹೋಪಚ್ಛಂದ್ಯೈಷಾಂ ಅಸಂಗ ದಶಾರ್ಥಿನಿ. ಓಕೆ. ತೃಷಿತ ಜನತಾ ತೀರ್ಥ ಸ್ನಾನ ಕ್ರಮ ಕ್ಷಪಿತೈನಸಾಂ. ತೃಷಿತ ಜನತಾ ತೀರ್ಥ ಸ್ನಾನ ಕ್ರಮ ಕ್ಷಪಿತೈನಸಾಂ. ವಿತರಸಿ ದಯೆ ವೀತಾತಂಕ ವೃಷಾದ್ರಿಪತೇಃ ಪದಂ. ವಿತರಸಿ ದಯೆ ವೀತಾತಂಕಾ ವೃಷಾದ್ರಿಪತೇಃ ಪದಂ. ವಿತರಸಿ ದಯೆ ವೀತಾತಂಕಾ ವೃಷಾದ್ರಿಪತೇಃ ಪದಂ. இந்த அர்த்த தீப்கச் கண்டிக்கலாம். கவிதார்க்கிக சிம்மாய கல்யாண குணசாலினே ஸ்ரீமதே வெங்கடேஷாய வேதாந்த குரவே நமஹ. ஸ்ரீமதே நிகமாந்த மகாதேசிகாய நமஹ. சர்வம் ஸ்ரீ வாசுதேவார்ப்பணமஸ்து.